न्यायशास्त्र प्रवेश रहितस्य दासस्य यद्यपि एतत्सभा प्रविवक्षैव नास्ति अथापि आयोजकानां देहलीशाधीशानां जीयस्वामीनां नियमानुसारेण एवं स्थलाचार्यपुरुषाणां अनन्तार्यवंश्यानां स्वामीनां नियमानुसारेण च सुदर्शनसुरद्रुमं सुरद्रुमः इत्यमुं ग्रन्थम् अधिकृत्य किञ्चिदिव प्रस्तोष्ये। अत्र अयङ्ग्रन्थस्तावत् तप्तशङ्खचक्रमुद्राधारणं प्रामाणिकम् इति स्थापनपरः अयङ्ग्रन्थः। अस्मिन् विषये एतदाचार्यवर्यात् प्रागेव बहवः ग्रन्थाः अपि प्रवृत्ताः, वादोऽपि प्रवृत्तः। किं बहुना भगवद्रामानुजाचार्यगुरुभूतेन यादवप्रकाशेन यतिराजसन्निधौ तप्त भवद्भिः अनुष्ठीयमानं तप्तशङ्खचक्रमुद्राधारणम् एवम् ऊर्ध्वपुण्ड्रधारणञ्च निष्प्रमाणकम् इत्याक्षिप्ते सति तैराचार्यैः श्रुत्याद्युदाहरणपूर्वकं द्वयमपि समर्थितम्। अयं विषयस्तावत् रामानुजाचार्यदिव्यचरितग्रन्थे स्पष्टः। अनन्तरं भट्टपराशरपादकाले राजसदसि अद्वैतिभिः अथवा स्मार्तैः इदं तावत् निष्प्रमाणकं शङ्खचक्रधारणं श्रीवैष्णवैः अनुष्ठीयमानं शङ्खचक्रधारणं निष्प्रमाणकम् इत्याक्षिप्ते सति तत्र राज्ञा अस्मिन् विषये प्रमाणं दर्शयितुं भवन्तः क्षमाः किम् इति पृष्टे सति भट्टपराशरपादैः श्रुतिवाक्यविधानतो दधानः स्वयमेनाम् अभितप्तचक्रमुद्रां भुज एव ममैव भूसुराणां भगवल्लाञ्छनधारणे प्रमाणम् इति राजसदसि। पश्यन्तु मम भुजे शङ्खचक्रमुद्रा विलसति, सैव प्रमाणं भवितुमर्हति इति आचार्यवर्यैः तत्र उत्तरे दत्ते सति। भट्टपराशरपादस्य वेदान्ताचार्यः इति बिरुदनाम्। तर्हि वेदान्ते अस्य अर्थस्य अलाभे एतदाचार्यस्य अनुष्ठानमेवं न स्यात् इति निश्चिन्वानेन राज्ञा एतदनुष्ठानमेव पर्याप्तम् अस्य अर्थस्य विश्वासाय इति मत्वा आक्षिपतो विद्वान् स राजा प्रतिक्षिप्तवान्। अतः भट्टपराशरपादकालेपि अयं विवादः श्रीवैष्णवैः अनुष्ठीयमानः शङ्खचक्रमुद्राधारणरूपः अर्थः प्रामाणिको वा न वा इत्यस्मिन् विषये विचारः आसीदिति ज्ञायते। अनन्तरं तत्र सच्चरित्ररक्षादौ एवं परिकरविजयादौ च अयं विवादः प्रवृत्तः। अनन्तरम् एतदाचार्यवर्यैः सुदर्शनसुरद्रुमः इत्यस्मिन् ग्रन्थे अत्र विषये प्रत्यक्षम् अनुमानं शब्दः इति त्रयमपि प्रमाणं भवति इति प्रदर्शितम्। अत्र प्रत्यक्षविषये ईश्वरस्य प्रत्यक्षं वर्तते अस्मिन् विषये, एवम् अस्मदादीनामपि तप्तशङ्खचक्रमुद्राधारणविषये प्रत्यक्षं वर्तते, एवं तस्य अलौकिकत्वांशे धर्मक्षन्तव्यं धर्मत्वांशे अलौकिकं प्रत्यक्षम् इति समाहितम्। एवं तप्तच शङ्खचक्रमुद्राधारणं धर्मः शिष्टाचारविषयत्वादिति अनुमानमपि दत्तम्। अनन्तरं प्रमाणानि उपन्यस्तानि, तत्र श्रुतौ तावत् पठ्यमानश्रुतिः खिलश्रुतिरिति द्वेधा विभागं स्वीकृत्य पठ्यमानश्रुतौ शतपथे तावत्
याज्ञवल्क्य इति होवाच इत्यारभ्य दशसु पर्यायेषु तप्तं चक्रं द्विभुजे धार्यम् इति वाक्यं दशस्वपि पर्यायेषु वर्तते इति इदं प्रमाणीकृतं प्रथमतः. अनन्तरं त्रिष्वपि वेदेषु पवित्रन्ते विततं ब्रह्मणस्पदे प्रभुर्गात्राणि पर्येषि विश्वतः इति ऐतिह्ये आरण्यके वर्तते इदं वाक्यम्. अतप्ततनुः न तदामो अश्नुते श्रुता सैद्वहन्तस्तत्समाश्रित इति इदं वाक्यं तावत् प्रथमतः पठ्यमान श्रुतिषु प्रमाणतया उदा इत्युक्ते व्याख्यानार्थम् इदं वाक्यं तावत् उपादत्तं तत्र आचार्यैः. अत्र पवित्रशब्दस्य पूयते पुनाति त्रायते चेत् यतः पवित्रम् इति निघण्टुः. अतः योगार्थस्तावत् परिशुद्धित्राणकर्तृत्वम् इति निघण्टौ तावत् सुदर्शने प्रयोगः इति ज्ञापनात् सुदर्शने तावत् अस्य शब्दस्य रूढिः वर्तते. अतः पवित्रन्ते विततं ब्रह्मणस्पते ब्रह्मणः पते नियन्तः ते पवित्रं त्वत्सम्बन्धि पवित्रम् इत्युक्ते अयं सुदर्शनः. विततं विततम् इत्युक्ते व्याप्तम् इत्यर्थः. सुदर्शनस्य कथं व्याप्तिः इत्युक्ते सर्वैः आस्तिकैः स्वीय भुजे दक्षिणभुजे सुदर्शनं धार्यते इति कृत्वा जगति अस्य व्याप्तिः वर्तते इति समाहितम्. उपरि ननु तत्र सुदर्शनमुद्रैव धार्यते न तु स्वयं सुदर्शनः धार्यते. अतः मुद्रायाः व्याप्तावपि कथं सुदर्शनस्य व्याप्तिः इति शङ्कायां भगवच्छास्त्रे लोह मुद्रायां तत्र सुदर्शन प्रतिमा इति विद्यते किल तत्र शास्त्रीयप्रतिष्ठा वर्तते इति कृत्वा तत्र सुदर्शनः सन्निहितः. अतः तद्वारा अत्र देहे विराजमानायां विलसमानायां मुद्रायामपि अस्य सन्निधिः वर्तते इति समाहितम्. अतः ते पवित्रं हे विष्णो ते पवित्रं जगति व्याप्तं पवित्रन्ते विततं ब्रह्मणस्पते प्रभुः गात्राणि पर्येषि पर्येषि इत्युक्तौ व्याप्नोषि इत्यर्थः. अतप्ततनुः न तदामो अश्नुते अतप्ततनुः सुदर्शनेन तप्त तनुः यस्य तद्भिन्नः इत्यर्थः स्वीक्रियते. ननु तत्र अस्मिन् पक्षे तेनेति अध्याहारस्य पूर्वं तावत् भगवान् प्रस्तुतः सुदर्शनस्यापि प्रस्तावः वर्तते परन्तु तेन अतप्ततनुः इति तेनेति पदस्य अध्याहारः स्यात् इति शङ्कायां तत्र उपब्रह्मणानुसारित्वात् नेमिना तप्ततनुः इति उपब्रह्मणे वर्तते इति कृत्वा प्रमाणानुसारी अयम् अध्याहारः न दोषाय इति समाहितम्. नेमिना तप्ततनुः अवगतं वदामि. पवित्रमित्यग्निः श्रुतवयो वर्तते पवित्रमित्यग्निः अग्निर्वै सहस्रारः सहस्रारो नेमिः नेमिना तप्ततनुः ब्रह्मणः सायुज्यं सलोकतामाप्नोति इति
सामवेद मैत्रायणीय शाखागत श्रुति। अतः श्रुतावेव अध्याहारस्य ज्ञापित ज्ञापनं वर्तते इति अध्याहार न दोषाय इति समानितम्। प्रभुर्गात्राणि पर्येषि विश्वतः अतप्ततनुः तदामो न तदामो अश्नुते आमः। आमः इत्युक्ते अपक्वः अदग्धपापः इत्यर्थः। ब्रह्मप्राप्तिप्रतिबन्धकपापः अदग्धः यस्य इति पर्यवस्यति सः एतादृशः अतप्ततनुः पुरुषः। तत् नाश्नुते तत् प्रसिद्धं ब्रह्म ओं तत्सत् इत्यादौ तच्छब्दस्य ब्रह्मनामत्वं वर्तते इति अत्र तच्छब्दः ब्रह्मपरः। तत् नाश्नुते अत्र ब्रह्मणस्पते इत्यत्र परमात्मैव विवक्षितः इति तु कथं ज्ञायते इति उपरिशङ्कायां तत्र ब्रह्मशब्दः चतुर्मुखपरः ब्रह्मणस्पत इति सम्बोधनमेव भगवत्परम् एवम् तत्रापि तत्र तत्तावत् न ब्रह्म असाधारणं किल ब्रह्मणस्पते इत्युक्ते ब्रह्मशब्देन ब्राह्मणोऽपि गृहीतुं शक्यः इत्याक्षिते कथं समीपे तत्र पवित्रशब्दे अपि विवादः वर्तते। पवित्रशब्दः सुदर्शनपरः वा न वा इत्यत्रापि विवादः वर्तते। योगार्थमादयो निर्वाहः कर्तुं शक्यते इति तत्र स्मार्तानाम् अभिप्रायः। चतुर्मुखनियामक नियन्तः इत्यर्थः। चतुर्मुखस्य नियन्त परमात्मा शेषभूतः वा श्रुतास यद्वहन्तस्तत्समासत इत्यस्य इदम् इत्यर्थः। इदं तप्तलाञ्छनं शरीरे वहन्तः तत्समासत तदनु तत् प्रसिद्धं मोक्षम् अथवा ब्रह्म अनुभवन्ति इत्यर्थः इति अस्याः श्रुतेः। एवं चरणं पवित्रमिति श्रुतिः प्रमाणीकृता। तदुपरि चमूषच्छेनः शकुनः इति अन्यः अन्यद्वाक्यमपि तत्र प्रमाणीकृतम्। उपरि बहवः खिलश्रुतयः प्रमाणीकृतः। तत्र एकं वाक्यम् उपादीयते दासेन अथर्वणि महोपनिषदि ब्रह्मसूक्ते दक्षिणेतु भुजे विप्रः बिभुर्याद्वै सुदर्शनम् सव्येतु शङ्खं बिभ्रियात् इति ब्रह्मविदो विदुः इति। विप्रः ब्राह्मणः सुदर्शनं दक्षिणेतु भुजे बिभ्रियात् सव्येतु शङ्खं बिभ्रियात् इति ब्रह्मविदः विदुः। बिभ्रियात् इत्युक्तौ प्रत्यवायप्रयोजकीभूत अभावप्रतियोगि चक्रादिकर्मकभरणानुकूलकृतिमान् इत्यर्थः इति। अत्र विप्रः बिभ्रियात् इत्यनेन धनवान् सुखी इत्यादिवत् उद्देश्यतावच्छेदक व्यापकत्वं विधेये भासते इत्यादिरीत्या विप्रस्य भरणम् आवश्यकम् इति ज्ञायते इति न त न तत्र अयम् अभिप्रायः तत्र अयमभिप्रायः तत्र तत्र स्मार्तानाम् एवमभिप्रायः। अत्र प्रमाणं नास्ति इति प्रथमकोटि शङ्खचक्रधारणे प्रमाणं नास्ति। यद्यपि प्रमाणं प्रदर्श भवद्भिः यदि प्रमाणमस्ति इति उच्येत प्रायेण पञ्चरात्रादावपि पञ्चरात्रादावेव दातुं शक्यते प्रदर्शयितुं शक्यते। पाञ्चरात्रप्रामाण्ये तु विवादः इति प्रथमकोटिः। यद्यपि पाञ्चरात्रे प्रामाण्यम् अस्ति इति स्वीकुर्मः तथापि तत्र विहितं तत्र विधिः नास्ति इति अपरा कोटिः। यद्यपि वाक्येन शङ्खचक्रमुद्राधारणं बोध्येत अथापि तत् न आवश्यकम् मुद्रा अवश्यं धार्या इति विधिः नास्ति इति तत्र विधायकत्वं वाक्यानां नास्ति इति
श्रुतौ एवम् अन्यत्रापि तत्र एवं कोटिः। अन्यच्च यद्यपि विधिः भवति तथापि तत्र सात्वतानामेव अयं विधिः, इत्युक्तौ देवलकानां वा तत्तन्त्रनिष्णातानामेव अयम् अवश्यं धार्यं सुदर्शनधारणम् आवश्यकम् इति तु न वैदिकानां सर्वेषाम् अथवा ब्राह्मणानां सर्वेषाम् अवश्यं धार्यम् इति न भवति, परन्तु सात्वतन्त्रनिष्णातानामेव भवति अयं नियमः इति तेषाम् अभिप्रायः। तत्र श्रुतिः प्रमाणीक्रियते, विप्रः बिभ्रियात् इति वर्तते किल, अतः सर्वस्यापि विप्रस्य एतद्धारणं विधीयते अनेन वाक्येन इति। तत्र विप्रत्वं नाम किम् इत्युक्तौ ऋग्वेदे श्रूयते निषुसीदगणपते गणेशुत्वामाहुर्विप्रथमं कवीनाम् इति, एवं विप्रस्य वा यजमानस्य वा गृहमिति च। तत्र उभयत्र सायनेन विप्रपदं मेधाविपरम् इति व्याख्यातम्। अतः अत्र विप्रशब्दः ज्ञानवैशिष्ट्यवाचि, प्रकृते विवक्षितं ज्ञानं तावत् शेषत्वादि विषयकं ज्ञानं परमात्मनः सर्वव्यापकत्वादि एवं स्वस्य व्याप्यत्वशेषत्वादि च यज्ज्ञानम् अवगाहते तादृशं ज्ञानं तत्र विवक्षितम् इति। एतज्ज्ञानप्रयोजनं सुदर्शनधारणम् इति, भगवान् मच्छेषीभूतः इति ज्ञानपूर्वकम् अस्माभिः अयं धार्यते इति, इयं धार्यते, इयं मुद्रा धार्यते इति अभिप्रायः। अत्र एतदुपरि तैः आक्षिप्यते भूर्जपत्रलेखनम् इति वर्तते। पूजायां तावत् यदा यदा विघ्नाः भवन्ति इति शङ्का भवति, तदा भूर्ज इति पूच्छामरम् इत्युच्यते। अत्र पत्रप्रचुरः अयं वृक्षः, पूच्छा इति द्रामिण्याम् उच्यते, तत्र अथवा हेम्नि सुदर्शनमुद्रां लिखित्वा तत् बन्धयित्वा पूजाम् आरभेत् इति वचनेषु दृश्यते। तत्परः अयं मन्त्रः स्यात् इति, तत्र अधिकारी तावत् यः विष्णुपूजाम् आरभेत सः तत्र अधिकारी, अत्र तावत् पूजान पुरस्तुता इत्यादिकं तावत् तत्र समाहितम्। उपरि विस्तरेण पाञ्चरात्रप्रामाण्यं संस्थाप्य पाञ्चरात्रप्रतिपाद्यत्वादपि अत्र मुद्रायाः आवश्यकत्वं सिध्यति। तत्र अयमेव प्रधानांशः, प्रमाणेषु क्वचित् नाङ्कयेत् न दहेत् विप्रम् इति वर्तते। अत्र तत्र कथं निर्वाहः इति चेत्, अत्र द्वेधा निर्वाहः, देवतान्तर मुद्रा न धार्या इत्येवं परः सः, यतोहि नाङ्कयेदिति सामान्यतः प्रवृत्तिः, वचनस्य निषेधस्य तावत् सामान्यतः प्रवृत्तिः वर्तते। भगवन्मुद्राधारणस्य सुदर्शनलाञ्छनस्य विशेषेण विधिः वर्तते इति अत्र उत्सर्गापवादन्यायप्रवृत्तिः इत्येवं समाहितम्। अन्यच्च क्वचित् एवं वर्तते, मृदा एवं तप्त आयसेन च मुद्राधारणं निषिद्धं वर्तते उपब्रह्मणेषु, तत्र वचनं वर्तते अवकाशाभावं न उपादीयते, अतः तत्र विशेषनिषेधः वर्तते किल, अयं सामान्यनिषेधः तत्र पर्यवस्यति, नाङ्कये न दहेद् विप्रम् इत्यादि वचनजा इत्यादि वाक्य अवगतः निषेधः, न तावत् तप्तं शङ्खचक्रमुद्राधारणं तत्र तन्निषेधाय न प्रवृत्तः, अपि तु तप्तायसादि कार्य मुद्राधारणं यद्वर्तते तन्निषेधार्थं प्रवृत्तः इति एवम् एतत् सर्वं ग्रन्थकारैः समाहितम्। अत्र इदानीं तावद् आयसा न क्रियते, तत्र तत्रापि वचनम् उपात्तं स्वर्णेन वा रूपेण वा ताम्रेण वा कांस्यादिना वा इति विधिवाक्ये तावद् एवं वर्तते। प्रायेण रजतादिनेव रजतमयमेव वर्तते, रजतमयम् अथवा ताम्रे रजतलेखनम् इत्यादि वा। तद्वचनाभासं स्वीकृत्यैव स्मार्थैः
एवम् आचर्यते वैष्णव अग्रे भोजनं न कर्तव्यं तत्रापि वचनं वर्तते तत्रापि सर्वम् उपादेय समाहितं तत्र मया श्रुतं अत्र विचारः बहवः वस्तुतः प्राचीनैः तैरपि अनुष्ठितमिदं मध्यकाले तु लुप्तं तैः तत्र निषिद्धं तत्र त्यक्तम् अपि च अस्माकं नास्ति अयमाचारः इति मध्ये प्रत्यवस्थानं कृतं तैः किन्तु तत् श्रमणार्थं गतशतके बहुभिराचार्यैः अनेके ग्रन्थाः रचिताः सन्ति सामान्यविधे एतादृश विप्रत्वादि अधिकारप्रयुक्तः खलु अयम् आचारः इति मत्वा सर्वेषां विशेषेण तत्र सदृष्टां दर्पणे इदं समाहितं यथा वा तत्र ब्राह्मणदम्पत्योः जातस्य शिशोः ब्राह्मण्यम् अन्तर्नीतं चेदपि उपनयनादिनैव कार्यकरं भवति वेदाध्ययनादि कार्य कार्योपयोगे भवति तथा भवन्तः बाह्यसे तत्र लाञ्छन आवाहनादिपूर्वकं देवतावाहनपूर्वकं कमपि तत्र विधिम् आचरन्ति चेदपि आचारं अनुतिष्ठन्ति चेदपि तत्र तत्र बहिः बाह्यतत्त्वचक्राङ्गनधारणे सत्येव समग्रवैष्णवत्वसिद्धिः देवता देवालयेषु आराधनादि अर्हता तदेव सिद्ध्यति इति संक्षेपेण तदुष्टमस्ति किन्तु बहु विचारः ग्रन्थेषु अस्ति एतावता विरमामि तास राघवंश श्रीमते रामानुजाय नमः समासवादः इति प्रवर्तते वादावली अत्र विचारः ब्रह्मजिज्ञासा इति पदं वर्तते तस्मात् समस्तपदात् कथं बोधः जायते इति विचार्यते तत्र चत्वारः पक्षाः उच्यन्ते एवम् अपरोपि सन्देहः अत्र उत्थाप्यते भाष्यकारैः आदौ उक्तं सूत्राक्षराणि व्याख्यास्यन्ते इति भाष्यादौ वर्तते तर्हि सूत्राक्षराणामेव व्याख्यानं कर्तव्यम् अस्मिन् ग्रन्थे आरम्भे एव षष्ठ्याः व्याख्यानं क्रियते तत् कथम् इति सन्देहोऽपि उत्थापितः वर्तते समासबोधविषये चत्वारः प्रकाराः उच्यन्ते एकैकम् अपि प्रकारम् आदाय अस्यापि सन्देहस्य समाधानं विविधं भवति इत्येव अस्य वादस्य सङ्ग्रहः प्रथमं षष्ट्याः अर्थवर्णनं न कर्तव्यं भाष्यकारैः तत्र तत्र शक्तिः ग्राह्यते तत्र तत्र लक्षणा ग्राह्यते एवञ्च पदमेव भाष्यकारैः प्रायशः व्याख्यायते शक्तिग्राहणं इत्यस्य शक्तिग्राहणं भाष्यकारैः क्रियते कुत्र आदावेव क्रियते प्रथमवाक्यमेव वर्तते अत्रायमथशब्दः आनन्तर्ये भवति इति प्रथमवाक्यं वर्तते अस्य वाक्यस्य तात्पर्यम् अथशब्दस्य आनन्तर्ये शक्तिः अस्ति इत्येव तात्पर्यम् अत्र ग्रन्थकाराः वाक्यवर्णनप्रकारं प्रदर्शयन्ति अत्र अयम् अथशब्दः आनन्तर्ये भवति पञ्चपदानि सन्ति अथशब्दः कर्ता भवति आनन्तर्ये इत्यत्र प्रकृत्यर्थः आनन्तर्यं नाम अव्यवहित उत्तरत्वं सप्तम्यर्थः वाचकत्वं भवति इत्यत्र भूधातुना धर्मः उच्यते सत्ता इति न धर्मः उच्यते इति भवति इत्यत्र आनन्तर्यवाच तस्य वाचकत्वस्य अभेदेन अन्वयः आनन्तर्यवाचकत्वरूपधर्म आख्यातेन आश्रयत्वम् उच्यते अथशब्दः आनन्तर्ये भवति इत्यस्य खण्डस्य अर्थः अथशब्दः आनन्तर्यरूपधर्म आश्रयः भवति आश्रयः आनन्तर्यवाचकत्वरूपधर्माश्रयः अथशब्दः इति अवशिष्टं पदद्वयम् अत्र अथ इति अत्र अत्र पदम् अयं पदम् अवशिष्टं वर्तते अत्र इत्यत्र प्रकृतिः तच्छब्दः एतत् शब्दः इदं शब्दः प्रकृतिः इदं शब्दः इदं शब्देन प्रथमसूत्रं गृह्यते त्रल् प्रत्ययः सप्तम्यर्थे वर्तते सप्तम्यर्थः घटकत्वम् इति
एतत् सूत्र घटकत्वमिति अर्थसंपन्नः ततःपरं ग्रंथकारैः घटकत्वं कुत्र अन्वेति इति न प्रदर्शितं परन्तु वाक्यबोधस्तु वर्णितः एतत् सूत्र घटकीभूत अथ शब्दः आनन्तर्य वाचकः भवति इति बोधस्तु प्रदर्शितः अयं बोधः पर्यवसितबोधः न तु शाब्दबोधः इति कश्चित् विमर्शः यदि अयमेव शाब्दबोधः इति एतत् सूत्र घटकीभूत इति वाक्यार्थवर्णनं कृतं तर्हि कुत्र हृदयं स्यात् तत्प्रत्ययार्थः घटकत्वं स तु आश्रयतासम्बन्धेन अथशब्दे अन्वेति इति मत्वा एतत् सूत्र घटकीभूत अथशब्दः इत्युक्तं स्यात् परन्तु अत्र इत्यस्य अथशब्दे अन्वयः न भवितुमर्हति अत्रत्यः अथशब्दः आनन्तर्ये भवति इति कथ्यते अत्रत्यः अथशब्दः इति विशिष्टमेकं सम्पन्नम् इति वक्तुं शक्यते तद्विशिष्टम् उद्दिश्य अत्रत्यः अथशब्दः यः तदुद्दिश्य आनन्तर्यवाचकत्वं विधातुं शक्यते एतत् सूत्रस्थः अथशब्दः इत्यत्रापि विशिष्टं सम्पन्नम् अत्र अथशब्दः प्रथमसूत्रे अथशब्दः इति कथ्यते तर्हि परस्पर अन्वयः न भवति विशिष्टः न सम्पद्यते एव कुतः न सम्पद्यते इति चेत् कारकाणां क्रियया एव अन्वयः अत्र सप्तमी अर्थः एव वर्तते कारकं तत् क्रियया एव अन्वयति भवति वक्ति इत्यनेनैव अन्वयति अतः अत्र कथं कुत्रापि भङ्गः न वक्तुं शक्यते एव एवं भूतले घटः अस्ति इत्यत्र अस्ति नैयायिकमध्ये कथं कथमिव स्यात् कथमिव स्यात् मीमांसकमते अस्ति एव सर्वत्रापि क्रियाशब्दाद्याहारं विना किमपि न चलति सत्यं प्रभाकर्म च तथा वर्तते एवं प्राभाकरेण क्रियान्वयं विना बोधः न भवितुमर्हति इति उच्यते अत्र इत्यस्य भवति इत्यत्रैव अन्वयः एतत् सूत्रे इत्यस्यापि भवति इत्यत्रैव अन्वयः भवति एतत् सूत्रघटकत्वविशिष्ट अथशब्दः इति न भवितुमर्हति एतत् सूत्रे अथशब्दः घटकत्वमेव नास्ति तत्र घटकत्वम् अधिकरणरूपमेव अन्यथा कथं सप्तमी भवति सप्तमी अधिकरणे चेत् सूत्रं वर्तते तयैव तेनैव सूत्रेण अत्र तेनैव सूत्रेण साक्षात् अस्ति किन्तु बहवः अर्थाः अनुभवान् अनुभवसिद्धाः स्वीक्रियन्ते अत्र अनुभवस्य भङ्गः न कर्तव्यः कुतः भूतले घटः अस्ति एतत् सूत्रे इत्येव अस्ति तावत् अत्र घटकत्वम् इति न उक्तम् एतत् सूत्रे इत्येव अस्ति न भवति इत्येव अभिप्रायः कुतः इदं वाक्यम् अस्मिन् प्रकरणे विद्यते इति तु वक्तुं शक्यते खलु किम् अत्र उच्यते अयं घटः अस्मिन् भूतले वर्तते इति यथा प्रतीयते इदं वाक्यं कुत्र अस्ति इदं वाक्यम् अस्मिन् प्रकरणे विद्यते प्रकरणं व्यापकं वर्तते तत्र घटकत्वमेव अधिकरणत्वरूपमेव तत्र घटकत्वम् इति वक्तव्यं तच्च अधिकरणत्वं न केवलं शब्दे एव शक्तावपि यदि घटकत्वम् इति स्यात् तर्हि तत्र द्रव्याणि इति तत्र सङ्ग्रहस्य आदौ आगच्छति तथैव मुक्तावल्यां शाब्दबोधस्य शब्दखण्डस्य आरम्भे तत्र वृत्त्यापदजन्यत्वमपि बोध्यं तत्रापि वृत्त्यापदजन्यत्वं बोध्यम् इति आगच्छति तत्र इत्यत्र घटकत्वमेव सप्तम्यर्थः तत्र द्रव्याणि इत्यत्र पदार्थघटकत्वं द्रव्ये एव अन्वेति तत् कुतः इत्युक्ते तच्छब्देन किं परामृशते पदार्थः ज्ञानविषयीभूतपदार्थः परामृशते द्रव्यं पदार्थे विद्यते इति न वक्तुं शक्यते तथा पदजन्यत्वं पदजन्ये उपस्थितो विद्यते इति न वक्तुं शक्यते तत्र ज्ञानविषयीभूतः कश्चित् पदार्थः वर्तते तत्र परस्परान्वयः भाति भवितुमर्हति घटकत्वम् उच्यते अधिकरणत्वरूपं घटकत्वं न घटकत्वं द्रव्यान् अन्वितं घटकत्वम् इति भवितुम् अत्र कारकं भाति इत्येव अन्यथा अत्रत्यः घटः नश्यति अत्रत्यः घटः नश्यति इति तु युज्यते एतद्देशसम्बन्धः कुत्र अवसीयते घटे खलु अत्रत्यः घटः इति एतद्देशसम्बन्धः घटे अवसितः तदुद्देशेन नाशः विधीयते अत्रत्यः घटः नष्टः इति अत्र घटो नष्टः इत्यत्र किं क्रियते
अत्र घटः इति एतदेश सम्बन्धः घटे अवसीय ततः परं नाशः विधीयते तदुद्देशेन इति न वक्तुं शक्यते। अत्र घटः इति न उद्देशः सम्पद्यते। तर्हि तत्र किं क्रियते? घटः अत्र नष्टः, अन्यत्र सर्वत्रापि तिष्ठति स्म, घटः अत्र नष्टः इति। विवक्षानुसारेण एतादृशवाक्यस्थले विवक्षानुसारेण भवति अत्र घटः नाम एतद् अधिकरणनिष्ठः घटः। तर्हि अत्रत्यः इति वक्तव्यम्, अत्र विद्यमानः इति अध्याहारः कर्तव्यः। अत्र घटः इति सम्पद्यते एव भवति, तत् स्वीक्रियते विवक्षानुरोधेन इति। तदर्थं यथा नञ् घटितस्थलेपि अत्रम् इति वा तत्रम् इति तत्र विचाराः सन्ति। अत्र घटः नष्टः इत्यत्र एतदधिकरणविशिष्टघटे नाश प्रतियोगित्वं विधीयते चेत् अत्र शब्दस्य घटे एव अन्वयः विद्यमानत्वक्रियानुसारेण इति वदामः। परन्तु विद्यमानत्वक्रियां विना अन्वयः न भवति इति प्रतीयते। अत्र घटः इति समीचीनं भवता मम अभिमतार्थः उचितं भवति इति। अत्राय मतशब्दान्तरे भवति इति अस्ति खलु अतशब्दः, अतशब्दः अत्र आनन्तर्ये भवति, अन्यत्र यत्र कुत्रापि अर्थे भवति अत्र आनन्तर्ये भवति इत्येव। इदानीम् अत्र घटो नष्टः इत्यत्र घटः अत्र नष्टः इति खलु अन्वयः, एवं च नाशस्य अधिकरणं भवति एतत् अन्वयः एवम् अत्र भवति इत्येव अन्वयः, अत्र भवति इत्येव अन्वयः। अत्र नश्यति इत्यत्र किं भवति? नाशस्य अधिकरणं साक्षात् घटः न भवितुमर्हति, कर्मद्वारा कर्तृद्वारा समीचीनं। किन्तु प्रमेयं विदुरुषन्तु, अधिकरणम् इति उच्यते खलु, अधिकरणस्य वसकारकत्वं कथं, क्रियासम्बन्धित्वं कथम् उपवाद्यते सर्वैः? कर्तृद्वारा एवम् एवम् अत्रापि अस्ति अत्र उच्यतां किं कः क्लेशः साक्षात् कथं भवति भवति प्रकृते तत्र वदामि तत्र घटकत्ववाचकत्वरूपधर्मः खलु भूशब्दार्थः धात्वर्थः तत्र अत्र भवति इति उच्यते। तत्र अत्र इति सप्तम्यर्थः कः वक्तव्यः? घटकत्वघटितमेव वक्तव्यं, परन्तु तत् कारकं भवति इति एव। साक्षात् अत्र इति इदं शब्दार्थः सूत्रं, तत्र सूत्रघटकत्वं वाचकत्वे वक्तव्यं खलु? सूत्रघटकभूशब्दभूधात्वरूपवाचकत्वधर्मे सूत्रघटकत्वं वक्तव्यं। सूत्रस्य वाचकत्वेन सम्बन्धः स्वघटक अतशब्दार्थद्वारा खलु? तत् सत्यं, स्वघटक शब्दवृत्तित्वं खलु सम्बन्धः, परन्तु अन्वयः न भवति। तर्हि अत्र घटः नश्यति इति तथैव घटः नश्यति अत्र नश्यति तदेव अनुभव अनुसरणे तु नैयायिकमतं यथा तद्वत् साक्षात् एव वक्तुं शक्यते। अत्र घटः इति सम्पद्यते एव, उद्देश्यः सम्पद्यते एव, अनुभवं सम्पद्यते एव, घटः न नष्टः अत्र एव घटः। भवद्भिः किम् उक्तं? तत्रत्यः इत्युक्तं, योजयित्वा उक्तं, तत्र घटः इति सम्पद्यते एव, तत्र भवितुम् अर्हति खलु। अत्र घटः चेत् अत्र चेत् एतद् देशे विद्यमानः एतद् देशे विद्यमानत्वेन यः विद्यते विद्यमानत्वम् अध्याहृतं सप्तम्यर्थः अध्यमानत्वं क्रिया विद्यमानं अधिकरणं खलु मास्तु आधेयत विद्यमानत्वं वृत्तिः आधेयत अत्र घट इत्यस्य एतन्निरूपित आधेयतावान् घटः सः व्युत्पत्तिवादे सः शब्दार्थे व्युत्पत्तिवादे सः नष्टः इदानीम् अत्र समीचीनम् एतेषामभिप्रायः घटत्वावच्छिन्नम् उद्दिश्य एतदधिकरणावच्छिन्न नाशप्रतियोगित्वं तत्र तु घटः अत्र नष्टः इदं समीचीनं किन्तु तथैव तद्विवक्षायमेव वाक्यं साधु इति न एतदधिकरणवृत्तित्वविशिष्टघटम् उद्दिश्य नाशप्रतियोगित्वमपि अत्रत्यघटः नष्टः इति अर्थे तत्रत्यघटः न नष्टः किन्तु अत्रत्यघटः नष्टः अत्रत्यः इति योजयित्वा उच्यते अत्र घटः नष्टः इति अत्र विशेषणेन तद् व्यावर्त्यते इति अहं वदन्नस्मि विशेषणकृत्यं वदामि तावदेव अत्र घटः नष्टः इत्यनेन किमर्थम् अत्र प्रयोगी चेत् तत्र सत्यः न नष्टः किन्तु अयम् इति सूचयितुम् अधिकरणवृत्तित्वेन घटः सूचनार्थं परस्परान्वयः अपेक्षते विशेषणं तदर्थमेव खलु विशेषणं तु तत्र पृथक् कृत्य प्रदर्शनार्थम् अयम् इयमपि विवक्षा सम्भवति इति दृष्टः तावदेव विवक्षादकारकाणि भवन्ति इति स्पष्टतः वर्तते यथा इदानीं तत्र भूमातुरभिः यदा उच्यते इदानीं ज्ञानज्ञापितमर्थः इति उच्यते
ज्ञान ज्ञापितं कुत्र विहितं न कुत्रापि विहितं तद्वत् यथा आचार्यैः उक्तं तथैव विवक्षातः अन्यः अपि अर्थः बहुत्र अवच्छेदकत्वं तृतीयार्थः कथं चेत् प्रकृत्यादिगणपठितं प्रकृत्यादिगुणाज्जातः इति पदवाक्यरत्नाकरश्लोकं प्रमाणतया वदन्ति वाचकत्वे सप्तमी कुत्रापि विहिता वा अष्टाध्याय्या नैव कर्तृकर्मणोकृति महाशय यदि कारकमिति निश्चीयते यदि कारकमिति यदि निश्चीयते क्रिया एव अन्वयः भवति इति विमृश्यतां विमृश्यतां शुद्धप्रकाशिका पङ्क्ति स्वारस्यं कुत्र भवति तद्रष्टव्यं भवति अत्र विद्यमान अध्याहारः इति शब्दस्य अथशब्दविशेषकत्वं स्वीकृतं खलु अत्र अयमिति पदद्वयेन अथशब्दः विशेषितः खलु एवं तर्हि अथशब्दविशेषणं विशेषणं साक्षात् लम्भनीयं वा साक्षात् लम्भनीयं वा घटः अत्र नष्टः इत्युक्ते साक्षादेव साक्षात् सम्भवति इति मत्वा यदि साक्षात् सम्भवति तदा साक्षात् अतः यदि श्रुतप्रकाशिकाचार्याणां विरोधः नास्ति इति उच्यते पर्योषितबोधे अपि वक्तुं शक्यते इति अमाशया एवमेव एवम् अग्रे अयं शब्दः तेन किम् उच्यते अत्र शब्दशिरस्कत्वम् अयं शब्देन उच्यते इदमः प्रत्यक्षगतम् इति कारिका वर्तते अयं शब्देन प्रत्यक्षधर्मः उच्यते इत्येव वक्तव्यम् अत्र शब्दशिरस्कत्वं प्रत्यक्षं वा इति चेत् कालस्य प्रत्यक्षत्वात् अतशब्दशिरस्कत्वं नाम अतशब्दपूर्वकालीनत्वमेव कालस्तु प्रत्यक्षः वर्तते अयम् इत्यनेन अतशब्दशिरस्कः इति खलु बुद्धिस्तत्वं खलु तत्र अयम् तच्छब्दादीनां तदादीनां बुद्धिस्तत्वम् उक्तं बुद्धिस्तत्व अवच्छिन्न उपलक्षितधर्म अवच्छिन्न बोधविषयक इति एवं उपलक्षितधर्म अवच्छिन्ने शक्तिः इति अस्ति अयम् इत्यत्र अयं शब्देन अत्र शिरस्तत्वेन परामृष्ट इति अयम् इति प्रत्यक्षतः तत्र भाष्यकाराणां प्रत्यक्षं अस्माकं तु तत् प्रत्यक्षं वा तत् प्रत्यक्षं भाष्यकराणामेव यस्य कस्यापि भवतु यस् तत्रैव चिन्त्यते इदानीम् अयं शब्देन अतशब्दशिरस्कत्वम् इति उच्यते इति अतशब्दशिरस्कत्वं चेत् तद् विशिष्टधर्मी उच्यते इति अतशब्दशिरस्कत्वस्य प्रत्यक्षत्वम् इष्यते तद् भाष्यकराणां वक्तुः अतशब्दशिरस्कत्वस्य प्रत्यक्षत्वं यतोहि अयं शब्देन गृह्यते खलु अयं शब्देन खलु अतशब्दशिरस्कत्वम् उच्यते भिन्नभिन्नस्थलेषु एव तथा क्वचित् अयं शब्दः तत्र प्रत्यक्षविषयमर्थम् आह अन्यत्र तु बुद्धिपरामृष्टमर्थमाह अत्र बुद्धिपरामृष्टत्वादेव अतशब्दशिरस्क इति उच्यते परन्तु ग्रन्थकराणां तथा अवतारणिका न क्रियते इदं प्रत्यक्षगतम् इति कारिका अनुसारेण क्रियतुं शक्यते वा तत्र श्रावणप्रत्यक्षविषयत्वात् एवं सत्यं तत्र अयम् इत्यनेन पुरतः तत्र प्रत्यक्षविषयः उच्यते वा अथवा तत्र अतशब्दशिरस्कत्वविशिष्टः उच्यते वा एकैः खलु अर्थः भवति प्रत्यक्षविषयः प्रत्यक्षञ्च कथम् इति चेत् अतशब्दशिरस्कत्वेन प्रत्यक्षं भवति अद्य अस्ति खलु तर्हि अतशब्दशिरस्कत्वस्य प्रत्यक्षत्वं वक्तव्यमिति पर्योसिति खलु अतशब्दश तत्रैव सन्देहः क्रियते अतशब्दशिरस्कत्वस्य प्रत्यक्षत्वं भवितुमर्हति वा इति भवत्येव अतशब्दशिरस्कत्वं नाम अतशब्दपूर्वकालीनत्वं कालस्य प्रत्यक्षत्वात् अतशब्दशिरस्कत्वं प्रत्यक्षं भवितुमर्हति इति परन्तु अतशब्दः एव न प्रत्यक्षं भवितुमर्हति यतोहि क्षणं क्षणम् अभिव्यक्तिः जायते अस्माकं सम्प्रदाये शब्दः आकाशसमवेतः गुणः एकैकस्मिन् अपि क्षणे शब्दस्य अभिव्यक्तिः जायते अतशब्दस्य प्रत्यक्षत्वं नास्ति तर्हि अतशब्दशिरस्कत्वम् इदानीम् आगामिशब्दः अतशब्दः इति तस्य श्रावणप्रत्यक्षं कथम् इति तु सन्देहः भवति खलु
अत्र शब्दशिरस्कत्वं कथं प्रत्यक्षेण गृहीतुं शक्यते इति तर्हि अत्र एवं समाधानं वक्तव्यं सान्निध्यमेव अत्र वर्तमाने वर्तमानसमीपे च लट्यता वर्तते समीपे अत्र प्रत्यक्षत्वं परिभाषितम् इति उक्तं तत्र वर्तमानम् इति अस्मत् पक्षे नैयायिकवत् एकक्षण इति न स्थूलकालः कतिपयक्षणपर्याप्तः कालः इति उच्यते तर्हि समीपं एकक्षणमात्रं क्षणद्वयम् इति तथा न उच्यते इति कश्चन खण्डकालः एव इति संस्कारविशेषेण वा इति तत्र कृत्वा सोपि स्वीकर्तुं शक्यते तर्हि यदि सहपक्षः आश्रियते तर्हि वर्तमानसामीप्यं न निरूपणीयमेव पदं बहुत्र ग्रन्थे निरूप्यते वर्तमानसमीपे लट् भवति इति व्यवधाने कश्चित् स्थूलकालः स्वीकृतः तदपेक्षया अयम् इति कथनकाले तु सुलभतया ज्ञातुं अथ अथातः इत्यत्र तु स्पष्टतया ज्ञातुं सामीप्यम् अस्ति इति तावत् शैक्यम् अस्ति खलु प्रथमसूत्रं पठित्वा दशमसूत्रपठनकाले तु वर्तमानसामीप्यम् एकसूत्रे उत्तरोत्तर शब्दयोर्मध्ये सत्यं सत्यम् इति अत्र शक्तिग्रहणं भाष्यकारैः कृतम् इत्युक्तं सान्निध्यमपि अस्ति खलु तदेव उक्तं एवम् एवम् इति शक्तिग्रहणं कृतं भाष्यकारैः प्रथमवाक्ये ईक्षतेर्नाशब्दम् इति अत्र लक्षणा ग्राह्यते यत्र शब्द एव न प्रमाणं शब्द एव प्रमाणं न भवितुं न भवति तत् आनुमानिकं प्रधानम् इति इदं वाक्यं लक्षणाग्राहकम् इति ग्रन्थकाराः कथयन्ति बहुव्रीहिः वर्तते न अशब्द न अशब्दमिति अशब्दशब्देन प्रधानं गृह्यते अन्यपदार्थः प्रधानं प्रधानेन सह समासघटकशब्दशब्दार्थस्य सम्बन्धः इदानीं भाष्यकारैः प्रदर्शितः तर्हि लक्षणा प्रदर्शितः इत्येव एवमिदं वाक्यं लक्षणग्राहकं भवति परन्तु प्रथमघट्टे षष्टिविषये यत् वाक्यं वर्तते प्रथमं किं क्रियते प्रथमः पक्षः लक्षणपक्षः एव ब्रह्मणो जिज्ञासा इत्यत्र ब्रह्मशब्दः ब्रह्मविषयके लाक्षणिकः राजपुरुषः इति वदेव राजसम्बन्धिनी ततः परम् अभेदेन अन्वयः इति अयं प्रथमः पक्षः द्वितीयः पक्षः लुप्तविभक्तेः स्मरणं भवति इति द्वितीयः पक्षः तृतीयः पक्षः राजपुरुषः इत्यत्र एव सर्वत्रापि समासस्थले समासघटकपदेन पदाभ्यां वा पदैः वा पदार्थाः उपतिष्ठन्ते तेषां परस्परसंसर्गः संसर्गविधया भासते वाक्य इव इति तृतीयः पक्षः चतुर्थः पक्षः वैयाकरणपक्षः शब्दस्य नूतनस्य नूतनार्थे शक्तिरेव अस्ति समासे शक्तिः इति ते वदन्ति एकार्थीभावलक्षणं सामर्थ्यम् इति वदन्ति नूतनशक्तिरेव अस्ति इति चत्वारः पक्षाः सन्ति श्रीमदनन्ताचार्याणां नत्वतत्त्वविभूषणग्रन्थात् यथामति किञ्चित् प्रमेयमत्र प्रस्तूयते यत्पादनिःसृतात् तीर्थात् शिवस्तु शिवतां गतः सर्ववेदान्तसारं तं नारायणमुपास्महे इति अयं श्लोकः आदौ निबद्धः स्वामिभिः अयं नत्वतत्त्वविभूषणग्रन्थः कुणिगल् रामशास्त्रिणां नवकोटिग्रन्थप्रतिकोटितया आविर्भूतः इतः पूर्वमपि आचार्याणाम् एतेषां पितृवर्यसतीर्थ्यैः तत्र अनन्तार्यवंशीयैः अकारकणि महाभाष्यम् अण्णङ्गराचार्यस्वामिभिः दशकोटिरत्नमाला इति कञ्चित् ग्रन्थं निबध्य नवकोटिग्रन्थः तत्र परास्तः पूर्वम् एतैरपि आचार्यैः तत्र नत्वतत्त्वविभूषणग्रन्थेन
स ग्रन्थः नवकोटिग्रन्थः परामृश्यते। कुणिगळ् रामशास्त्रिभिः अपरोपि ग्रन्थः सत्प्रतिपक्ष विषये शतकोटि नामा ग्रन्थः तत्र रचितः। तस्यापि सत्प्रतिपक्ष विभाजकपत्र ग्रन्थेन अनन्ताचार्यस्वामिभिः तत्र निरासः विहितः अस्ति। किञ्च एतयोः विदुषोः परकालमठे साक्षादपि विवादः प्रस्तुतः इति ज्ञायते। वादावल्यां दृश्यत्व अनुमाननिरासः इति कश्चन वादः वर्तते। तत्र साक्षात् उल्लिखन्ति आचार्याः स्वामिनस्तत्र मध्यस्थाः रामशास्त्रिणः वादिनः, वयं तु प्रतिवादितान् आस्थितवन्तः इति श्लोकं तत्र रचितवन्तः सन्ति। तत्र प्रकृते च नततत्त्वविभूषणग्रन्थे शिवपदस्य तत्र नारायणपदस्य शिवपरत्वं कथञ्चित् स्थापनीयम् इति प्रयस्यतां पूर्वपक्षिणां वादः तत्र परास्तः वर्तते। आदौ अत्र खण्डनप्रकारः अति चमत्कारावः वर्तते। साक्षात् विषयं प्रथमतः अप्रविष्टाः, पूर्वपक्षिणां प्रतिज्ञादिप्रकारमपि बहुधा परिशीलयन्ति आचार्याः। नवकोटिग्रन्थे आरम्भे एवं प्रतिज्ञातं वर्तते, कारणवाक्यघटक तत्र शिवस्य जगत्कारणत्वसिद्धेः कारणवाक्यघटकनारायणशब्दस्य शिवपरत्वसिद्ध्यधीनत्वात् आदौ तदेव विचार्यते इति। नाम शिवः एव जगत्कारणमिति स्थापनीयं चेत् तदर्थम् एकोह वै नारायण आसीत् इत्यादि श्रुतिसिद्धनारायणशब्दस्य शिवपरत्वं व्यवस्थापनीयम् इत्यतः अस्मिन् ग्रन्थे नारायणशब्दः शिवपरः इति मया व्यवस्थाप्यते इति प्रतिज्ञा कृता। किन्तु इदमत्र विमृष्टव्यं, शिवस्य जगत्कारणत्वसिद्धेः इति यदारब्धं तत्र सा सिद्धिः किं रूपा इति उच्यता। सिद्धिर्नाम निश्चयः, शिवस्य जगत्कारणत्वसिद्धिर्नाम शिवविशेषकजगत्कारणत्वप्रकारकनिश्चयः। किन्तु निश्चयो नाम न यः कश्चित् यत्किञ्चित् रूपः, किन्तु अनाहार्य अप्रामाण्यज्ञान अनास्कन्दितः वक्तव्यः। तर्हि तत्र शिवस्य जगत्कारणत्वसिद्धिर्नाम शिवविशेषकजगत्कारणत्वप्रकारक अनाहार्य अप्रामाण्यज्ञान अनास्कन्दितनिश्चयः इति वक्तव्यम्। अयं च निश्चयः शैवभिन्नसमवेतः विवक्षितो वा शैवसमवेतः विवक्षितो वा, किञ्च अत्र वादश्चेत् शैवभिन्नान् अयं शैवभिन्नान् प्रति अयं विषयः ग्राहणीयः खलु, तदर्थं खलु वादः प्रवृत्तः। किं च शैवभिन्नसमवेतः अयं निश्चयः इति वक्तव्यं, शैवभिन्नान् वैष्णवानपि अङ्गीकारयितुं खलु अयं ग्रन्थः रचितः। एवञ्च शिवस्य जगत्कारणत्वसिद्धिः इति पदेन शैवभिन्नसमवेतः एतादृशनिश्चयः विवक्ष्यते वा इति चेत् तन्न सम्भवति। यतः शैवभिन्नानां तु शिवो न जगत्कारणम् इति बाधनिश्चयसत्त्वात् ईदृशनिश्चयः उत्पत्तुं नार्हति। उत्पद्यते चेदपि सः आहार्यः एव भवितुम् अर्हति। ननु सर्वदा शैवभिन्नानां शिवः न जगत्कारणं शिवः न जगत्कारणम् इति स्फूर्तिर्न भवति। किञ्च यदा अयं बाधनिश्चयः नास्ति तदा शिवः जगत्कारणम् इति सिद्धिः तत्र उत्पत्तुम् अर्हति खलु चेत् सत्यं, किन्तु अर्हति चेदपि सः निश्चयः अप्रामाण्यज्ञान आस्कन्दित एव भवति। नैव नैव शैवभिन्नेष्वपि तत्र विशेषदर्शनशून्याः भवन्ति खलु केचन, तत्र शैवभिन्नेषु वैष्णवादिष्वपि तत्र पण्डिताः वा अन्ये प्राज्ञाः ते एव खलु जानन्ति शिवः न जगत्कारणं नारायणैव जगत्कारणम् इति। अन्ये ये तावत् विशेषदर्शनम् अप्राप्तवन्तः तेषु शैवभिन्नेषु अयं निश्चयः भवितुम् अर्हति खलु इति चेत् अस्तु भवति, किन्तु तादृशनिश्चयः सर्वथा नारायणपदस्य शिवकारणत्वसिद्ध्यधीनो नास्ति। कुतः इति चेत् अनुमानादिनापि तादृशनिश्चयः भवितुम् अर्हति। शिवः जगत्कारणम् इति ग्राहयितुं किमर्थं नारायणपदम् अन्यथा व्याख्यायते इति प्रश्नः। नैव शैवसमवेतनिश्चयः अतः शैवभिन्नेष्वपि विशेषदर्शनरहिताः ये तेषु तादृशनिश्चयः अपेक्षितः खलु इति चेत् तत्तु अनुमानेन वा तत्र भवितुमर्हति। अतः इदं किमर्थम् इति नैव शाब्दबोधरूपनिश्चयः आवश्यकश्चेत् नारायणपदव्याख्यानं कर्तव्यं खलु। शैवभिन्नानां वैष्णवादीनां शिवः जगत्कारणम् इति एतादृशः शाब्दबोधात्मकनिश्चयः आवश्यकश्चेत्
अवश्यं नारायणपदस्य शिवपरत्वं मया व्यवस्थाप्यम् इति चेत् तदापि न गुरुवाक्याधीनः यत्र शाब्दबोधः तत्र किमर्थं तत्र एतत् श्रुतेः उपपादनं तत्र नावश्यकमेव इति पुनः व्यभिचारः नैव नैव श्रुत्यधीनशाब्दबोधे शिवे जगत्कारणत्व शिवविशेषकजगत्कारणत्वप्रकारक श्रुत्यधीनशाब्दबोधसिद्ध्यर्थम् इदं व्याख्यानम् अपेक्षते इति चेत् तदापि न एको रुद्रः न द्वितीया यतस्थे इत्यादि श्रुतिवाक्यादीनः यः बोधः तत्र नारायणपदव्याख्यानं तु नापेक्ष्यते व्याख्यानं नापेक्ष्यते स बोधः अतः इदम् अयुक्तं नैव नैव तत्र एको हवि नारायण आसीत् इति श्रुतिवाक्यादीनः यः शाब्दबोधः तदर्थं तु मम उपपादनम् अपेक्ष्यते इति चेत् तदपि न कुतः लक्षणया एव बोधः क्रियतां बोधः उपपाद्यतां नारायणशब्देन लक्षणया तत्र श्रियःपतिः बोध्यते इति स्वीकारे अपि सम्यक् तत्र सर्वं निर्वहति किमर्थं नारायणपदस्य अन्यथा व्याख्यानं कर्तव्यम् अतः सर्वथा इयं भवतां तत्र शिवय तत्र लक्षणया नारायणपदात् शिवः बोध्यताम् अतः नारायणपदस्य अन्यथा व्याख्यानप्रवृत्तिः भवतां सर्वथा अयुक्ता इति प्रथमं खण्डनं विहितं तदुपरि तत्र विप्रतिपत्तिवाक्यं पूर्वपक्षिभिः इत्थं दर्शितं तत्र नारायणशब्दः शिवपरो न वा इति विप्रतिपत्तिः तत्र विधिकोटिः तत्र शैवानाम् अद्वैतीनां निषेधकोटिः तदितरेषां श्रीवैष्णवादीनाम् अपि च तत्र शिवनारायणशब्दः शिवपरः इति सामानाधिकरण्येन विधिकोटिः नारायणशब्दः न शिवपरः इति निषेधकोटिस्तु अवच्छेदकावच्छेदेन इति नाम तात्पर्यं किमिति चेत् शैवैरपि अन्यत्र नारायणशब्दः श्रियःपतिमाः इति तत्र स्वीकृतमस्ति कारणवाक्यघटकनारायणशब्दस्य खलु तेषां शिवपरत्वम् अभिमतम् अतः सामानाधिकरण्येन विधिकोटिः तत्र अवच्छेदकावच्छेदेन निषेधकोटिः इति उक्तं तत्र इत्थं खण्डितम् इदं प्रथमतः अयुक्तं तत्र अवच्छेदकावच्छेदेन श्रीवैष्णवादयः निषेधन्ति इत्येव न वयमपि तत्र नारायणशब्दस्य शिवपरत्वम् अङ्गीकुर्म एव लक्षणया वा अन्यार्थेन वा कः अन्यार्थः इति चेत् विचित्रतया अत्र व्युत्पत्तिं प्रदर्शयन्ति आचार्याः नारायणः इत्यस्य तत्र जीवानां समूहः नारं जीवसमूहः तस्य अयः इत्यनेन तत्र हितविधिः भक्तिप्रपत्ति अन्यतररूपः तत्र हितांशः तस्य णः णः नाम कण्टकः इत्यर्थः नानार्थकोषे कण्टकः इति एवञ्च भगवदुपासनप्रपत्तिप्रतिबन्धकभूतः इत्यर्थस्तु अस्माकमपि अभिमतः एव शिवे कथमिति यतः भगवद्भक्तिं तत्र शिवं ये उपासितुं तत्र उपास्तुं तत्र प्रवृत्ताः ते तु परिमितफलवाञ्छया तत्र शिवम् अन्यां देवतां वा उपासते ते तदा तु तत्र भगवत् उपासनं तदधीनमोक्षश्च तेषां प्रतिबद्धः भवति अतः एतादृश अर्थः तत्र नारायणः इत्यस्य जीवसमूहस्य हितप्रतिरोधकः इत्यर्थः अस्माकम् अभिमत एव अतः साकल्येन वयं नारायणशब्दस्य शिवपरत्वं नाङ्गीकुर्मः इति अयुक्तम् इति उक्तं तदनन्तरं तत्र शिवपरत्वम् इत्युक्तं खलु किं नाम इदं साध्यम् इति अति तत्र परिष्काराः महोदय किमिति एवं हा सत्यम् इदानीम् अणः इति पृथक् पदं खलु अणः भवन्तः इदानीं प्रधानविषये आगच्छन्ति वा पूर्वदर्शिता व्युत्पत्तिस्तु अणः अणः इति पृथक् अक्षरम् अणः इति अक्षरं खलु अयनपदे पदघटक अकारः नकारः नास्ति सः अणः न भवति खलु न भवति स्वत एव तत्र टवर्गीय णकारः स्वत एव स्वत एव मूर्धन्यः खलु अयं तत्र तु दन्त्यः खलु नकारः तत्र दन्त्यः एवम् इदानीं नारायणशब्दः शिवपरः इति उक्तं तत्र शिवपरत्वं नाम किम् इति पञ्चधा षोडः तत्र तत्र विकल्पकृतः शिवपरत्वं नाम किं शिवप्रतीति इच्छया उच्चरितत्वम् अथवा तत्र शिवप्रतीतिजनकत्वप्रकारक इच्छाविशेष्यत्वं प्रथमपक्षद्वयं तु तत्र इष्टमेव तत्र पश्यन्तु तत्र प्रथमपक्षद्वये विधौ तत्र
तत्र सिद्धसाधनं निषेधे बाधः भवति। कथमिति चेत् नारायणशब्दः शिवपरः इत्यत्र शिवप्रतीति इच्छया उच्चरितः चेत् शैवैः उच्चार्यमाणः नारायणशब्दः शिवप्रतीति इच्छया एव उच्चरितः इति अस्माकम् अभिमतमेव। अतः निषेधे बाधः, अपि च स्वरूपासिद्धिः तत्र विधिकोटौ। अतः शिवप्रतीति इच्छया उच्चरितत्वं वा शिवप्रतीतिजनकत्वप्रकारक इच्छाविषयत्वं वा शिवपरत्वं चेत् तद् न अवतिष्ठते इति नैव, तथा मास्तु। शिववाचकत्वम् इति वदामः, शिवपरत्वं नाम शिववाचकत्वम् इति चेत् तदापि सिद्धसाधनम्, अस्माकमपि तदभिमतमिति। तत्र कथम् अभिमतं शिववाचकत्वं नारायणशब्दस्य कथम् अभिमतम् इति चेत् तत्र उच्यते, तत्र नारायणः इत्यत्र अयनशब्दः वर्तते, नारपदोत्तरत्वविशिष्टः अयनशब्दः, विशिष्टं शुद्धान् नात्रिच्यते इति न्यायात् अयनशब्दः अभिन्नः। अयनशब्दश्च अधिकरणसामान्यमाह, अधिकरणत्वेन रूपेण तत्र शिवः अपि प्रतिपादित एव अयनशब्देन इति मत्वा शिववाचकत्वं शक्त्या शिवबोधकत्वं तु अस्ति एव इति नैव, मम तथा अभिप्रायो नास्ति। विशिष्ट आनुपूर्व्या शिवबोधकत्वं मम अभिमतम् इति उपरि वदति। विशिष्ट आनुपूर्वी नाम नारायण इत्यत्र तत्र नकारोत्तर अकारोत्तर इत्यादिरूपेण यद् ऋणत्वम् अन्ते अणकारोत्तर अत्वम् एतादृश आनुपूर्व्यवच्छिन्न शिववाचकत्वम् इति चेत् अत्र प्रमेयदूषणं दीयते। इदं तु वस्तुतः भवतः अपि अनभिमत एव इति। कुतः इति चेत् तत्र रूढ्यर्थः नास्ति इति मत्वैव योगार्थोपपादने प्रवृत्तः पूर्वपक्षी। रूढ्या तत्र शिवः बोधयितुं न शक्यते इति अङ्गीकृत्यैव कथञ्चित् तत्र अनुशासन अर्थम् अन्यथा कृत्य तत्र योगेन प्रतिपाद्यः श्रिय तत्र शिवः अपि नारायणशब्दादिति प्रवृत्तिः पूर्वपक्षिणा। अत्र तु विशिष्ट आनुपूर्व्यवच्छिन्नवाचकत्वं नाम समुदायशक्तिः। समुदायशक्तिस्तु रूढिः, समुदायशक्तिर्नास्ति इत्यङ्गीकृत्य खलु उपरि योगार्थप्रतिपादने प्रवृत्तः, अत इदं तवैव अनभिमतम् इति खण्डितम्। एवं रूपेण तत्र इदं तु शिवपरत्वं किम् इत्यत्र एते विकल्पास्सन्ति, अपि च तत्र स्वमत अज्ञानमपि बहुधा तत्र उपपाद्यते अस्मिन् ग्रन्थे। अत्यल्पीयान् ग्रन्थः किन्तु मीमांसाविचारः, अद्वैतविचारः, तर्कपरिष्कारास्सन्त्येव, व्याकरणसूत्राणां तत्र परिष्कृतरीत्या अर्थवर्णनम् इति सर्वम् अत्र संलग्नं वर्तते। तत्र पूर्वम् अन्तिमविषयम् उक्त्वा अत्र उपसंहरामि। तत्र किमर्थं ग्रन्थप्रवृत्तिः इति पूर्वम् उपपादितं, तत्र आक्षेपः प्रतिपादितः। अन्ते ते वदन्ति नैव नारायणशब्दस्य शिवपरत्वं कथञ्चित् उपपादनीयं, नैव लक्षणया उपपाद्यतां पर्याप्तविषये, नैव यदि शक्तिः सम्भवति किमर्थं लक्षणा अनुसर्तव्या, अतः शक्या एव नारायणशब्दः शिवं बोधयति इति अहं प्रतिपादयामि इति। तत्र उच्यते इदं भवत् मद अज्ञानविजृम्भितम्। कुतः शाङ्करभाष्ये का रीतिरनुसृता आकाश अधिकरणादौ इति चेत् योगापेक्षया रूढिपूर्वकलक्षणायाः एव बलीयस्त्वम् अङ्गीकृतम्। इदमेव पूर्वमीमांसायां प्रोद्ग्रात्र अधिकरणसिद्धम् इत्यपि तेषाम् अभिमतम्। अत एव आकाश अधिकरणे अपि पूर्वपक्षे तत्र आकाशः भूताकाशे एव प्रसिद्धः भगवति चेत् स गौणः इति पूर्वपक्षः उपपादितः। सिद्धान्ते तु तन्न खण्डितं, गौणत्वम् अङ्गीकृत्य तत्र गौणत्वेनैव अयम् आकाशशब्दः भगवन्तमाः इति सिद्धान्तितमस्ति शाङ्करभाष्ये। अतः भवत्पक्षे योगापेक्षया रूढिपूर्वकलक्षणा एव बलीयसि इति मत्वा त्वया अत्र कारणवाक्यघटकनारायणशब्दस्य लक्षणया शिवबोधकत्वम् अङ्गीकर्तुं शक्यते, अत्र क्लेशेन शक्तिः न उपपादनीया इति अत्र प्रतिपादितमस्ति। उपरि तत्र णत्वविधायकसूत्राणां परिष्कृतरीत्या तत्र अर्थवर्णनं च अत्र विहितं वर्तते। अत्यन्तं तत्र प्रौढः अनेकविषयगर्भः अयं शब्दतः अल्पीयान् ग्रन्थः इति तस्य केवलं दिग्दर्शनमिदानीं तत्र दासेन प्रदर्शितं। तत्र एतदवसरे तत्र बहुभिः तत्र विद्वद्भिः अनन्ताचार्यस्वामिनाम् अनेकेषु ग्रन्थेषु विचार उपक्षेपाः कृताः इति वक्तव्यं, यतः साक्षात् स्वामिवर्याः एव श्रीभाष्यादौ कामपि तत्र पङ्क्तिं स्वीकृत्य तत्र सुदूरं तत्र विचारं तत्र प्रस्तुवन्ति। क्रोडपत्रम् इत्युच्यते, क्रोडपत्रं नाम अल्पम् अंशं स्वीकृत्य तत्र सुदूरं विषयविचारः, अनल्पकल्पनाजालप्रयुक्तः तत्र विचारप्रवाहः येषु दृश्यते ते ग्रन्थाः वा क्रोडपत्राणि इति व्यवह्रियन्ते। तादृशक्रोडपत्रमेव स्वामिवर्याणाम् एकैकः वादार्थः अपि, तत्रापि कश्चन अंशः अत्र तत्र स्वीकृतः सर्वैरपि विद्वद्भिः, तत्र अत्यन्तं
तत्र समीचीनया सुष्ठुशैल्या तत्र उपपादितः तत्र विषयविचारः अयं तु अल्पारम्भः एव अयम् उपरि तत्र स्वामिवर्याणां तत्र अवतारोत्सवकाले इतोपि अधिककालेन अधिकविद्वांसः तत्र अधिकान् विचारान् प्रस्तुवन्ति इति तत्र भावये வித்வத் சதசை ரொம்ப பிராச்சீன பிரக்கிரையிலேயே நடத்தி கொடுத்ததற்கு அடியேன் கிருதஜ்ஞதா ஆவிஷ்காரம் பண்ணுகிறேன். உண்மையில் சுவாமிகளுக்கெல்லாம் உபன்யசிக்கிறதுக்கு ஒரு அவகாசம் அரை மணி கூட கிடைக்கல, இல்லை அவ்வளவுதான் கிடைக்கிறதுன்னு வச்சுப்போம் அரை மணி. ஆனால் இதுக்காக இவ்வளோ தூரம் எழணும், இந்த இங்கேருந்து அவ்வாளுடைய இடத்தை விட்டுட்டு இவ்வளோ தூரம் ஒரு நாள் பூரா பிரயாணம் பண்ணி இங்கே வந்து திருப்பி ஒரு நாள் கூட அதெல்லாம் கூட பார்க்காமல் இங்கே வந்து சுவாமிகள் எழுந்தருளியிருந்தது அவர்களுடைய ஒரு பெரிய அந்த அனந்தாரியரிடத்துல அந்த சுவாமிகளுக்கு இருக்கக்கூடிய கௌரவத்தை காட்டுகிறது. என்ன வேணுமானால் நாம் சொல்லலாமே தவிர இது நமக்காக வரல, அவருக்காக வந்தா. அக்ரஹாரண சுவாமி சாதித்தாப்படி இது ஆரம்பம்தான். இன்னொரு பெரிய சதஸ்ஸு திருநாராயணபுரத்தில் நடத்தணும்னு பாரித்து கொண்டிருக்கிறோம். அது அவசியம் சுவாமிகள் இதே போல் எழுந்தருளி, இன்னும் கூட இதில் அன்வைக்கக்கூட சுவாமிகள் யார் இருக்காளோ அவள் கூட எழுந்தருளலாம். எல்லாம் சுவாமிகள்கிட்ட கலந்து ஏற்பாடு பண்ணுறோம். இப்பொழுது நடந்த சதஸ்ஸு என்கிறது இங்கே அனந்தாழ்வான் கைங்கரிய சபையினுடைய ஒரு ஆதரவோடு இந்த அனந்தாழ்வான் அவதார ஸ்தலமான சிறுபுதூர் என்கிற கிரங்கூரில் நடைபெற்றிருக்கிறது. இதற்கு முக்கியமான காரணம் என்னென்னா, சென்னையில் இருக்கக்கூடிய சரஸ்வதி பண்டாரம் கமிட்டி என்று, அது யோகி பார்த்தசாரதி கார் சுவாமி என்று ஒரு பெரிய மகான், அவர் இந்த மாதிரி கிரந்த பிரச்சாரத்திலலாம் ரொம்ப ஈடுபாடு கொண்டு திருவல்லிக்கேணியிலேயே ஒரு பெரிய பாடசாலை மாதிரி ஒரு இடத்தை ஏற்பாடு பண்ணி அங்கே நிறைய கிரந்த காலக்ஷேபங்களெல்லாம் நடத்தியிருக்கார். அங்கே காலக்ஷேபம் சொல்கிறதுக்காக தான் திருமலை அனந்தான் பிள்ளை குன்னபாக்கம் சீனிவாசார் சுவாமி அவர் அங்கேயே திருவல்லி காஞ்சிபுரத்துலேருந்து திருவல்லிக்கேணியிலேயே எழுந்தருளி இருந்து நித்தியம் அங்கே பகவத் விஷய காலக்ஷேபம் பண்ணுற பொழுது அதுக்காகத்தான் முதல் முதல்ல யோகி பார்சாயங்கார் சுவாமி தாளபத்திரங்களை எல்லாம் சுவீகரித்து அதில் எல்லாம் நிறைய பாட்டபேதங்களை எல்லாம் திருத்தி அவரெல்லாம் பண்ணி முதல் முதல்ல பகவத் விஷயத்தை அச்சிட்டவர் யோகி பார்சாயங்கார் சுவாமி தான். அதுதான் முதல் முதல்ல அஞ்சு வியாக்கியானங்கள், ரெண்டு அரும்பதங்கள், இன்னும் உண்டான விசேஷ வியாக்கியானங்கள் எல்லாவற்றோடும் சேர்த்து ஒரு பத்து பத்தையும் தெலுங்கு அக்ஷரத்தில் அச்சிட்டார் அவர். முதல் பகவத் விஷய பதிப்பு அதுதான். அத்த சுவாமி வந்து மூட்டை கட்டி எடுத்துகிட்டு போய் பத்ரிகாசிரமம் வரைக்கும் எடுத்துகிட்டு போய் அங்கே பத்ரிநாதனுடைய திருவடிகளில் வச்சு எடுத்துகிட்டு வந்தார் அப்படின்னெல்லாம் அவருடைய சரித்திரத்தில் எழுதி வைத்திருக்கிறார்கள். அந்த சுவாமி ஒரு பெரிய தர்மஸ்தாபனம் சரஸ்வதி பண்டாரம் என்று ஒரு பெரிய தர்மஸ்தாபனத்தை ஏற்பாடு பண்ணியிருக்கார். அந்த சரஸ்வதி பண்டாரத்தினுடைய சார்பில் தான் இந்த சதஸ் இப்பொழுது நடத்தப்பட்டது. அது என்ன, இங்கே சுவாமிகளுக்கெல்லாம் ஏதோ எச்கிஞ்சித்து சமர்ப்பித்த சம்பாவனையும் கூட அந்த சரஸ்வதி பண்டாரம் கமிட்டியினுடைய நிதி என்கிறது சொன்னேன், அதுக்காகத்தான் சொன்னேன். இதே போல் மேலே திருநாராயணபுரத்தில் விசேஷமாக நடத்தணும், அங்கே இதை விட இன்னும் சிறப்பாக பண்ணணும் அப்படின்னு தான் எல்லாரும் பாரித்து கொண்டு இருக்கிறோம். சுவாமிகள் அவசியம் எழுந்தோடு இருந்து அதை நடத்தி வைக்க வேணும்னு அப்படியே பிரார்த்தித்துக் கொள்ளணும். அந்த மகான் அவ்வளோ பெரிய காரியத்தை 40 திருநட்சத்திரம் தான் எழுந்தருளி இருந்தார், அதில் இவ்வளோ காரியத்தை அவர் சாதித்திருக்கிறார் என்று நினைத்து பார்த்தால் நிச்சயமாக நமக்கெல்லாம் நடுங்கிறது. நம்மெல்லாம் என்ன பண்ணியிருக்கோம், நான் அடியேன்னு சொல்லிக்கிறேன், என்ன பண்ணியிருக்கோம், நம்மெல்லாம் ஒன்றுமே பண்ணலை. அதுபோல் ரெண்டு பங்கு ஆக போகிறது, ஆனால் ஒன்றுமே பண்ணலை நம்மெல்லாம். ஆனால் அந்த சுவாமி அதெல்லாம் அவதார புருஷாள், அவளால் முடியறது. அப்படிப்பட்ட சுவாமிகளை இவ்வளவோ பண்ணி வைத்துட்டு போனதை நாம் வரும நினைவு கூறுகிறோம், அவ்வளோதான், வேறு ஒன்றும் இல்லை. அதுதான் நம்மால் பண்ணக்கூடிய கிருதஜ்ஞத்தை. தொடர்ந்து திருநாராயணபுரத்தில் வைரமுடி உற்சவத்தினுடைய நடுவிலேயே கூட அதை ஏற்பாடு பண்ண முடியுமா என்றும்
ஆலோசித்து கொண்டிருக்கிறோம். அது அங்கே இருக்கிற சௌகரியங்களை பார்க்கணும். உற்சவத்தினுடல வச்சுட்டா எப்படி இருக்கும் என்னன்றதெல்லாம் கேட்டால் தான் தெரியும். சுவாமிகள்லாம் அவசியம் எழுந்துள்ள வேணும்.